व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयाद्दनकमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्यव्याख्याने। मान्याः साम्प्रतं महाभाष्यस्य षष्ठाध्यायस्य प्रथमपादस्य व्याख्यानं चलति। अधुना यावत् एतस्य अध्यायस्थपादस्य प्रथमपादस्य तावत् पूर्वदिने शङ्गः सम्प्रसारणं पुत्रपत्योस्तत्पुरुषे इति सूत्रस्य व्याख्यानं सञ्जातमासीत्। अद्य यथासमयं बन्धुनि बहुव्रीहौ गृहीज्या वै व्यधि वष्टि विचति वृश्चति पृच्छति भृज्यतीनां ङिति च इति सूत्रद्वयस्य व्याख्यानं भवति। तत्रादौ बन्धुनि बहुव्रीहौ इति सूत्रस्य व्याख्यानम् अस्माभिः यथामति विधीयते। तत्रादौ काशिकाग्रन्थः। काशिकाग्रन्थे तावत् एतस्य सूत्रविषये कथितमस्ति यत् शङ्गः सम्प्रसारणम् इत्यस्य अत्र अनुवृत्तिर्भवति। तेन बन्धुशब्दे उत्तरपदे बहुव्रीहौ समासे शङ्गः सम्प्रसारणं भवति इति एतस्य सूत्रस्य तात्पर्यं वर्तते। यदात्र प्रयोगः अत्र दत्तः वर्तते, कारीशगन्ध्या बन्धुः अस्य इति कारीशगन्धी बन्धुः कौमुदगन्धी बन्धुः। अत्रापि किमस्ति, कारीशगन्ध इति शब्दात् तत्र शङ् प्रत्ययः भवति, तेन कारीशगन्ध्या इति भवति। कारीशगन्ध्या बन्धुः अस्य इति विग्रहे अत्र बहुव्रीहि समासे सति कारीशगन्ध्या बन्धुः इत्यवस्थायाम् अनेन सूत्रेण सम्प्रसारणे पूर्वरूपे च कृते सति कारीशगन्धी बन्धुः एवमेव कौमुदगन्धी बन्धुः इति प्रयोगो सिद्ध्यतः। अत्र काशिकाकारः किञ्चित् भिन्नतया विचारयति। तत्र पदकृत्यरूपं विचारः वर्तते। कारीशगन्धी बन्धुः कौमुदगन्धी बन्धुः इति प्रयोगद्वयस्य साधनं कृतं, किन्तु तत्र प्रश्नः भवति, बन्धुनि समासे इति सूत्रं भवतु नाम बहुव्रीहौ इति किमर्थम् इति प्रश्नः भवति। तत्रोच्यते, चेत् बन्धुनि समासे इति रूपं स्यात् सूत्रस्य, तर्हि कारीशगन्ध्यायाः बन्धुः अत्रापि सम्प्रसारणं स्यात्। तेन कारीशगन्ध्या बन्धुः इति षष्ठी समासेपि स्वरूपं न स्यात् इत्यर्थः। अर्थात् अत्रापि सम्प्रसारणे सति कारीशगन्धी बन्धुः इत्येव रूपं भवेत्, कारीशगन्ध्या बन्धुः इति रूपं न भवति। अतः अत्र बहुव्रीहि इति ग्रहणं क्रियते। बहुव्रीहि ग्रहणं कृते यतोहि अत्र षष्ठी तत्पुरुषसमासः अर्थात् तत्पुरुषसमासः वर्तते।
स्माद्धेतोः अत्र प्रवृत्तिः एतस्य न भवति इत्यर्थः। तेन कारीशगन्ध्या बन्धुः इत्येव रूपं जायते। कारीशगन्धी बन्धुः इति रूपं तत्पुरुष समासेन भवति इति अनेन सिद्ध्यति। अत्रापि पूर्वदेव अर्थात परम कारीशगन्धी बन्धुः इत्यत्रापि भवत्येव, यतोहि अत्र शङन्तस्य अत्र किं भवति प्रधानत्वात्, यतोहि तत्पुरुषे उत्तरपदात् प्रधानः तत्पुरुषः इति कृत्वा अत्र कारीशगन्ध्या इति शब्दस्य परमश्चासो कारीशगन्ध्या इति परम कारीशगन्ध्या इति रीत्या अत्र तथा भवितुमर्हति इति तात्पर्यं वर्तते। अतः अत्रापि बन्धूनि बहुव्रीहौ इति सूत्रेण अत्र सम्प्रसारणे सति परमकारीशगन्धी बन्धुः इति भवति। अतिकारीशगन्ध्या बन्धुः इत्यत्र तु न भवति। कथमिति? अत्र शङन्तस्य तावत् अप्रधानत्वात्, यतोहि अत्र उपसर्जनं भवति। कारीशगन्ध्याम् अतिक्रान्तः अतिकारीशगन्ध्या इति भवति। अत्र कारीशगन्ध्या इति शब्दः उपसर्जनं भवति, प्रधानं न भवति। समाद्धेतोः अत्र न प्रवर्तते इति तात्पर्यम्। अत्र एवमेव कारीशगन्ध्या परमबन्धुः इत्यत्रापि न स्यात्, यतोहि अत्र बन्धुशब्दः इत्यनुपूर्विरूपः एव अत्र गृहीतः भवति। अतः अत्र कारीशगन्ध्या बन्धुधनः कारीशगन्ध्या परमबन्धुः अर्थात कारीशगन्ध्या बन्धुधनं यस्य अथवा कारीशगन्ध्या परमबन्धुवस्य इति उभयत्रापि एतस्य प्रतीतिर्न भविष्यति। यतोहि अत्र यस्य ग्रहणं भवति तस्यैव तत्र स्यात्। अत्र न तु तत्र तदन्तस्य न तु तदादेव ग्रहणं भवति। एवम् अत्र बन्धुधनः अत्र किम् अस्ति? बन्धुशब्दः अत्र आदौ वर्तते, अतः अत्र एतस्यापि ग्रहणं न भवति। परं बन्धु तत्र बन्धुशब्दः अन्ते भवति, एतस्यापि ग्रहणं न भवति। अस्माद्धेतोः अत्र यादृशः समुदायः अत्र गृहीतः वर्तते तादृशः एव समुदायः अत्र गृह्यते। बन्धुशब्देव उत्तरपदे बहुव्रीहौ अत्र समासे शङः सम्प्रसारणं भवति। बन्धुधन इत्यत्र न केवलम् अत्र बन्धुशब्दः, अत्र बन्धुधनशब्दः, एवमेव परं बन्धु इत्यत्र न केवलं बन्धुशब्दः परं बन्धुशब्दः। अतः अत्र उभयत्र अथवा एवं भूतेषु स्थलेषु सम्प्रसारणविधायकस्य बन्धूनि बहुव्रीहौ इति सूत्रस्य प्रवृत्तिर्न जायते इति अनेन ज्ञायते। अपि च बन्धूनि इति नपुंसकलिङ्गनिर्देश शब्दस्वरूपापेक्षया पुल्लिङ्गाभिधेयोऽयं बन्धुशब्दः। अत्र प्रश्नः भवति, अत्र बन्धूनि बहुव्रीहौ इति सूत्रे बन्धूनि इति नपुंसकलिङ्गस्य प्रयोगः कथं वर्तते? यतोहि बन्धुशब्दः नित्यपुल्लिङ्गः, तस्य नित्यपुल्लिङ्गत्वात् बन्धौ बहुव्रीहौ इति भवेत् नाम। अत्र तु बन्धुशब्दस्य सप्तमी एकवचने तत्र बन्धौ इति रूपं भवति। बन्धौ बहुव्रीहौ इति रूपम् इति सूत्रस्वरूपं स्यात्। कथं बन्धूनि बहुव्रीहौ इति स्वरूपं वर्तते सूत्रस्य प्रश्नः जायते। तत्र काशिकाकारः वदति, अत्र बन्धु इति पदेन अत्र बन्धुपदम् अपेक्षितं वर्तते। अतः बन्धुपदम् इति स्वरूपमादाय शब्दस्वरूपमादाय अत्र नपुंसकलिङ्गस्य प्रयोगः वर्तते। कथयति च बन्धूनि इति नपुंसकलिङ्गनिर्देशः शब्दस्वरूपापेक्षया, अर्थात बन्धु इति शब्दस्वरूपे परे बहुव्रीहौ समासे शङन्तस्य समासे यः स्यङ् तस्य सम्प्रसारणं भवति इति तात्पर्यं वर्तते। किन्तु प्रयोगे तावत् यः बन्धुशब्दः सः पुल्लिङ्गः एव प्रवर्तनीयः, पुल्लिङ्गाभिधेयोऽयं बन्धुशब्दः। अतः अत्र कारीशगन्ध्या बन्धुः अस्य एवमेव अत्र विग्रहः स्यात्, न तु कारीशगन्ध्या बन्धु अस्य एवं रूपेण नपुंसकलिङ्गस्य प्रयोगः न भवति इत्यर्थः। हेतु बन्धुशब्दः नित्यपुल्लिङ्गः वर्तते।
एवमेव अग्रे तत्र वार्तिकं भवति मातृच मातृक मातृषु मातच मातृक मातृषु क्षमता मातच मातृक मातृषु अर्थात तत्र मातृशब्दे परे मातृक शब्दे परे मातृशब्दे परे एवं अत्र बहुव्रीहि समासे एव संज्ञा संप्रसारणं भवति विकल्पेन समासः भवति विभाषया बहुव्रीहौ एव कारीषगन्ध्या मातः अस्य इत्येवं बहुव्रीहि कृते एतस्मादेव उसंख्यानात् अत्र पक्षे मातृशब्दस्य मातृच आदेशः भवति तात्पर्यं किमस्ति अत्र किमस्ति यः शब्दः वर्तते मातृशब्दः तत्र कारीषगन्ध्या माता अस्य इति विग्रहः एतस्मिन् विग्रहे मातच मातृक मातृषु इत्यत्र किं भवति अत्र कारीषगन्ध्या माता एवं बहुव्रीहौ कृते एतस्मादेव वार्तिकात् अत्र मात्रच इति आदेश मातच इति आदेशः भवति चकारान्तः पक्षे मातृशब्दस्य मातच इति आदेशः तत्र चित्करणसामर्थ्यात् बहुव्रीहि स्वरम् अन्तोदात्तत्वं बाधते बहुस्वर अन्तोदात्तत्वं बाधते अर्थात् चितः इति अन्तोदात्तः भवति मातृमातृ शब्दयोश्च भेदेन उपादानादिर्थ इति कदापि विकल्प्यते तो मातृ शब्द मातृक शब्द अनयोः भेदेन उपादानात् ग्रहणात् अतः नादितस्य इति सूत्रेण अत्र कप प्रत्ययः सह विकल्पेन भवति तेन कारीष गन्धी मातः यदा मातच प्रत्ययः मातच आदेशः भवति मातृशब्दस्य स्थाने तदा कारीष गन्धी माता इति भवति सम्प्रसारणे सति एवमेव तत्र यतो हि वैकल्पिकः अत्र सम्प्रसारणं तेन यदा सम्प्रसारणं भवति तदा कारीषगन्धी मातः यदा न भवति कारीषगन्ध्या मातः एवमेव यदा मातृशब्दस्य अत्र कप् प्रत्ययः भवति नदितस्य इति सूत्रेण तेन तदा कारीषगन्धी मातृकः यदा संगः संप्रसारणं न भवति तदा कारीषगन्ध्या मातृकः यदा कप् प्रत्ययोपि न भवति अथ च मातच आदेशोपि न भवति तदा कारीषगन्धी माता कारीषगन्ध्या माता एवं रूपेण बन्धुनि बहुव्रीहि सूत्रस्य सम्यक् व्याख्यानम् अत्र काशिकाकारेण पिहितं वर्तते अधुना वयं तत्र भाष्यदृष्ट्या विचारयामः भाष्ये बन्धुनि बहुव्रीहौ इति सूत्रस्य कीदृशं व्याख्यानं वर्तते अत्र ध्यानं देयं यत्र केवलम् एकमेव वार्तिकम् उपन्यस्तं वार्तिककारणे एतस्मिन् सूत्रे यस्य वार्तिकस्य व्याख्यानम् अधुना काशिकादृष्ट्या अस्माभिः विहितं तदस्ति वार्तिकं मातज मातृक मातृषु संगः प्रसार्यौ विभाषया अर्थात कारीषगन्ध्या माता इति विग्रहे पक्षे किं तत्र मातृशब्दस्य स्थाने मातच इति आदेशे सति कारीषगन्ध्या माता गान्ध्या माता अस्य इति विग्रहे यदा संप्रसारणं भवति तदा कारीषगन्धी माता एवं भवति मातच आदेशे सति यदा यतो हि वैकल्पिकः वैकल्पिकं संप्रसारण विधानं वर्तते यदा न भवति संप्रसारणं तदा कारीषगन्ध्या माता एवं एतस्य रूपं जायते यदा नदितस्य इति सूत्रेण कप् प्रत्ययः भवति यथा पूर्वमुक्तमासीत् तदा कारीषगन्ध्या माता अस्य इति विग्रहे अत्र समासादिकार्ये सति संप्रसारणं यदा अनेन सूत्रेण भवति वार्तिकेन वा वैकल्पिकः तत्र संप्रसारण विधान विशेषः तदा कारीषगन्धी मातृकः इति जायते अत्र यत्र कप् प्रत्ययः भवति
यदा न भवति संप्रसारणं तदा कार्यस्य मात्रिका एवं यदा न तु मातच आदेशः भवति न च कप् प्रत्ययः भवति तदा कार्यस्य माता अस्य इति कार्यस्य माता संप्रसारणे सति संप्रसारणाभावे कार्यस्य माता इति भवति। एतस्मिन् विषये कैयटः किञ्चित् वदति तद्दृष्ट्यापि विचारणं करणीयम्। कार्यस्य माता अस्य इति बहुव्रीहौ कृते अस्मादेव वचनात् अर्थात् मातच मातृक मातृषु संग प्रसार्यौ विभाषया इति वार्तिकेन अत्र मातृशब्दस्य मातच आदेशः भवति। चकारः स्वरार्थः वर्तते तेन पूर्वपद प्रकृतिस्वरत्वं बाधित्वा अत्र अन्तोदात्तं भवति चितः इति सूत्रेण। मातृ शब्दयोश्च भेदेन उपादानात् अत्र नादृतस्य इति सूत्रेण पक्षे समासान्त प्रत्ययः भवति इति एतस्य तात्पर्यं वर्तते एवं अत्र वर्तते। अत्र पूर्वपद प्रकृति स्वरत्वम् इत्यस्य तात्पर्यं भवति अत्र बहुव्रीहौ प्रकृत्या पूर्वपदम् इति सूत्रेण प्राप्तः यः स्वरः स एव पूर्वप्रतिस्वरः कथ्यते इति तात्पर्यं वर्तते। तो एवं रीत्या एतस्य व्याख्यानं सूत्रस्य भाष्यदृष्ट्या वर्तते। अधुना ग्रहीज्या वै व्यधि वष्टि विचति वृश्चति पृच्छति भृजति नाम ङीति च इति सूत्रविषये विचारः अस्माभिः क्रियते। एतस्मात् सूत्रात् प्राक् वचिस्वपि यजादीनां किति इति सूत्रं वर्तते। एतस्मिन् सूत्रे भाष्यग्रन्थः नास्ति। ग्रहीज्या वै व्यधि वष्टि विचति वृश्चति पृच्छति भृजति नाम ङीति च सूत्रे अत्र विचारयति। तत्र काशिकाकारः सः कथयति ग्रहीज्या इत्यत्र ग्रह इत्यनेन ग्रह उपादाने इति धातोर्ग्रहणं भवति। ज्या इत्यनेन ज्या वयोहानो इति धातोः। वै इत्यत्र वेय धातुः अत्र वेय धातुः वर्तते। तो वेय धातुः तस्य स्थाने वै इति आदेशः भवति। तो वेय धातु वेय तंतु संताने एवं रूपेण वर्तते। व्यथ धातु ताडने वर्तते यस्य व्यधि इति रूपम् अत्र दर्शितम्। एवं वष्टि इत्यत्र वश धातु वशकान्तौ इति धातुः। एवं विचत इत्यत्र व्यच व्याजीकरण इति धातुः वर्तते। वृश्चति इत्यत्र ओ वृष्टु छेदने इति धातुः। पृच्छति इत्यत्र प्रच्छ गीप्सायाम् इति धातुः। एवं भृज्यति इत्यत्र भ्रश्च पाके इत्येतेषां धातूनां ग्रहणमत्र कृतं वर्तते। तत्र किं भवति उच्यते एतेषां धातूनां गीत प्रत्यये परे अत्र चकारोपि वर्तते ङीति च इत्युक्तमस्ति। तो चकारात् कित प्रत्यये वा परे तो ङीति प्रत्यये परे अथ च चकारात् किति च प्रत्यये परे संप्रसारणं भवति। यदा ग्रह इत्यत्र संप्रसारणं भवति तेन गृहीतः इति भवति। गृहीतवान् इति जायते कित विषये ङीत विषये तत् गृह्णाति जरी गृह्यते इति भवति। एवं ज्या वयोहानि धातोः यदा क्ता प्रत्ययः तदा जीनः यदा क्तवतु प्रत्ययः तदा जीनवान् यदा अत्र जीनः जीनवान् इत्यत्र ल्वादिभ्यः इति सूत्रेण अत्र क्तवतु तकारस्य नकारादेशः भवति। एवं अत्र यदा यतोहि ज्या वयोहानुः इति धातुः क्र्यादिः वर्तते यस्य जिनाति इति रूपं भवति। श्ना प्रत्ययः अत्र ङित् भवति। अत्र एकं नियमः अत्र वर्तते अपित् तत्र सार्धातुकम् अपित् सार्धातुकं ङिद्वद् भवति। श्ना इति प्रत्ययः विकरणप्रत्ययः सः शित् वर्तते शित्वा तत् सार्धातुकसंज्ञा भवति। किन्तु अत्र अपित् सार्धातुकः अयं प्रत्ययः वर्तते इति कृत्वा अत्र तस्य ङिद्वद्भावः जायते। ङित्वात् अत्र ङिति परे ज्या इत्यस्य संप्रसारणाधिकारे सति जिनाति इति रूपं भवति। तस्मादेव ज्या धातुः यदा यङ् प्रत्ययः क्रियते तदा जे जीयते इति रूपं जायते। अत्र जे जीयते भवति किम्
तत्र हला इति संप्रसारणे दीर्घे कृते प्वादीनाम इति ह्रस्वः क्रियते तेन जे जीयते इति रूपं जायते। एवं वय धातु इति वै लिटि परतः वेयो वै आदेशः भवति तस्य ङिद्वद्भावात् किदेव अत्र उदाहरणं क्रियते ऊयतुः ऊयुः इति उदाहरणम् अत्र वेय धातुः वर्तते। यद्येवं वै ग्रहणम् अनर्थकं यजादिषु वेय पठ्यते अत्र यद्येवं वै ग्रहणम् अनर्थकं ययादिषु वेय पठ्यते नैवं शक्यं लिटि तस्य वेयः इति प्रतिषेधो वक्तव्यः। तात्पर्यं किमस्ति? लिटि परतः वेयो वै इति आदेशः भवति तस्य ङिद्वद्भावात् कितः एव उदाहरणमत्र ऊयतुः ऊयु इति वर्तते। यद्येवं तर्हि वै ग्रहणम् अनर्थकं स्यात् यजादिषु वेयः पठ्यते तेनैव अत्र सम्प्रसारणं स्यात् इति कश्चन अत्र प्रश्न तत्र जिज्ञासां कृतवान्। तस्य उत्तरं ददाति ग्रन्थकारः नैवं शक्यं लिटि तस्य वेयः इति प्रतिषेधो पठ्यते। लिटि परे तस्य वेयः अत्र यजादिषु वचस्वपि यादीनां कित्ते सूत्रेण अत्र सम्प्रसारणे निषेधः भवति इति कृत्वा अत्र न भवति। तत्र यथैव स्थानिवद्भावाद् वैर्विधिः एवं प्रतिषेधो प्राप्नोति अर्थात् यथा वेयः वै इति आदेशे कृते सति यथा वै इत्यत्र स्थानिवद्भावात् अत्र सम्प्रसारणे विधिः प्राप्नोति एवमेव स्थानिवद्भावात् वै तत्र वै अपि अत्र प्रतिषेधो प्राप्नोति। उच्यते नैष दोषः लिटि वयो यः इति यकारस्य सम्प्रसारण प्रतिषेधात् वयेः विधौ ग्रहणं प्रतिषेधे च अग्रहणम् अनुशास्यते। अतः लिटि वयो इति सूत्रेण यकारस्य सम्प्रसारण प्रतिषेधात् वयेः विधौ ग्रहणं प्रतिषेधे च अयम् अनुशास्यते अर्थात् वय इत्यत्र यकारस्य सम्प्रसारणं न भवति इत्येव तात्पर्यं वर्तते। सत्यमेतत् एष एवार्थः साक्षात् निर्देशेन वयः स्पष्टीक्रियते। एष एवार्थः अयम् अर्थात् अयमेव अर्थः साक्षात् निर्देशेन वयः स्पष्टीक्रियते यत् वय इत्यत्र यकारस्य सम्प्रसारणं न भवति इत्यर्थः। व्यध इति धातुः यत्र सम्प्रसारणे सति यदा व्यध धातुः ता प्रत्ययः भवति क्तवतु प्रत्ययः तदा विद्धः विद्धवान् इति ङिति विध्यति अर्थात् तत्र व्यध धातुः अयं तत्र दिवादिगणे पठितः वर्तते। तस्मात् शन् प्रत्ययोऽपि अपि सार्वधातुकं भवति इति कृत्वा तस्य ङित्वात् अत्र सम्प्रसारणे विध्यति इति भवति। यदा यङ् प्रत्ययः तदा वे विध्यते इति भवति। वर्षकान्तौ धातु तस्माद् यदा क्त प्रत्यय क्तवत् प्रत्यय तदा उषितः उषितवान् अत्र सम्प्रसारणं भवति अनेन सूत्रेण। ङिति तावत् उष्टः उशन्ति इति रूपम् अत्र दत्तं वर्तते। व्यच धातुः व्यच व्यक्तिकरणे अस्मादेव यदा क्त प्रत्ययः तदा सम्प्रसारणे सति विचितः विचितवान् इति भवति। ङिति तावत् विचति वे विच्यते विचति इति रूपम् अर्थात् व्यच धातुः अयं यः वर्तते सः तुदादिगणे वर्तते। तत्र तुदादिभ्यः श इति श प्रत्ययः भवति सोऽपि अपित् सार्वधातुकं भवति कृत्वा तत्संज्ञत्वात् तस्य उदाहरणमत्र दत्तं वर्तते विचति इति। वे विच्यते इति यङन्तस्य उदाहरणं वर्तते। व्यचेः कुटादित्वं मनसि प्रतिपादितं तेन सर्वत्र इणिति प्रत्यये सम्प्रसारणं भवति उद्विचिता उद्विचितु उद्विचितव्यम् इति। अर्थात् व्यच धातोः कुटादित्वं मनसि एवं रूपेण अत्र प्रतिपादितं वर्तते। तेन सर्वत्र इणित् प्रत्यये परे सम्प्रसारणं भवति तेन उद्विचिता उद्विचितुम् उद्विचिता इति व्यच धातोः तत्र यदा त्रिच् प्रत्ययः भवति तदा उद्विचिता इति रूपं यदा तोन् प्रत्ययः उद्विचितं यदा तव्यत् प्रत्ययः उद्विचितव्यम् एवं रूपेण अत्र दत्तं वर्तते। एवं ब्रश्च धातुः यदा क्ता प्रत्ययः तदा वृक्णः वृक्णवान् प्रश्नः भवति अत्र कुत्वं कथं भवति यतोहि ब्रश् इति वर्तते अत्र वृक्णः इति कथं जायते अर्थात् अत्र कुत्वं कथं जायते उच्यते ब्रश् ब्रज इति अत्र श भवति ब्रश् यः ब्रश् इति चकार तस्य श इति मूर्धन्य शकारादेशः तत्र
तो ब्रश्व इति षत्वेन भवितव्यम् इति प्रश्नः भवति। कथमत्र कुत्वं ब्रश्व इति षत्वं न भवितव्यम्, अतः षत्वमत्र स्यात्। उच्यते निष्ठादेशा षत्वस्वर प्रत्यय विधीड विधिषु सिद्धो वक्तव्यः। तत्र षत्वं प्रति नत्वस्य सिद्धत्वात् झलादिर्निष्ठा न भवति इत्यर्थः। तथा षत्वस्वर प्रत्यय विधीड विधिषु निष्ठादेशः अर्थात यह अत्र तकारः तकारस्थाने नकारः भवति, स निष्ठादेशः। निष्ठास्थानिक आदेशः निष्ठादेशः। सः आदेशः षत्वस्वर प्रत्यय विधिड विधिषु स्वर विधान षत्व विधाने स्वर विधाने प्रत्यय विधाने इड विधि विधाने एतयोः सिद्धः भवति। तत्र षत्वं प्रति नत्वस्य सिद्धत्वात् झलादिनिष्ठा न भवति। अत्र षत्वं प्रति नत्वस्य सिद्धत्वात् झलादिर्निष्ठा न भवति, झलादिर्निष्ठा अत्र न भवति। कुत्ते तु कर्तव्ये तद् असिद्धमेव प्रवर्तते इति कुत्वम् अत्र कृतं। गीति अत्र वृश्चति परिवृश्चति इति रूपं दत्तं वर्तते। एवं पृच्छधातोः पृष्टः पृष्टवान्, गीति पृच्छति परिपृच्छते इति प्रश्नः इति नङ् प्रत्यये प्रश्ने चासन्नकाले इति निपातनात् अत्र सम्प्रसारणं न जायते। एवं भ्रस्य धातोः इदक्ताक्तवतु प्रत्ययः तदा भृष्टः भृष्टवान् इति भवति। ङिति प्रत्ययः वृज्यति इति भवति, परिवृज्यते इति जायते। अत्र यङि सकारस्य झलां झषति तेन जस्त्वेन दकारः स्तोषण इत्यनेन तत्र जकारः इति भवति। एवं रूपेण भ्रज इत्यस्य भ्रज इति रूपं जायते, सम्प्रसारणे भृज इति रूपं जायते। तो एवं एतत् सूत्रविषये विचारः अत्र कृतः वर्तते काशिका ग्रन्थे। अधुना वयम् अत्र विचारयामः भाष्ये गृहीत्या वै व्यधि वष्टि विचति पृच्छति पृच्छति भृजितनां गीति च सूत्रस्य विषये कीदृशः विचारः वर्तते। भाष्यकारः वै ग्रहण विषये कथयति। ग्रही विषये ज्या विषये तु न किञ्चित् वदति। वै ग्रहणं किमर्थं न वेय यजादिषु पठ्यते, वेयश्च वैरादेशः क्रियते। अत्रात् वै ग्रहणमत्र न करणीयम्, यतोहि न वेय यजादिषु पठ्यते। वेय धातुः यजादिगणे एतस्य पाठः नास्ति। अपि च वेयस्य वै इति आदेशः भवत्येव। वै इति रूपेण ग्रहणं तस्य भवति, वेय इति रूपेण तस्य ग्रहणं न भवति। उच्यते तत्र यजादीनां कित्येव सिद्धम्। तत्र यजादिषु किति परे ए भवति, गिति परे न भवति। तत्र एतस्यात् गिदर्थः अयम् आरम्भः, गिदर्थम् एतस्य आरम्भः कृतः। तदर्थात् वै इत्यस्य पाठः यत् ङित् प्रत्यये परेऽपि सम्प्रसारणं भवेत् तदर्थं वर्तते। तच्च न तत् न स्यात्। लिटि अयम् आदेशः लिट् च किदेव, अर्थात् लिटि परे अत्र वै इति आदेशः भवति, लिट् च कित् भवति। तर्हि कित्वादेव सिद्धं स्यात्, किमर्थम् अत्र वै इत्यस्य ग्रहणं वर्तते इति प्रश्नः जायते। एतस्य विषये भाष्यकारः कथयति अतः उत्तरं पठति। वै ग्रहणं वेयः प्रतिषेधात् इति उत्तरं वर्तते। अर्थात् वै ग्रहणमेव अत्र करणीयम्। कथं? वेयः प्रतिषेधात्। वेयो लिटि प्रतिषेधं वक्षति स वयेर्माभूत्। अर्थात वेयः संप्रसारण विषये अत्र प्रतिषेधम् आगे कथनीयं वर्तते। सः प्रतिषेधः वय इत्यस्य न स्यात्, एतदर्थम् अत्र वै ग्रहणं करणीयं, वे ग्रहणं न करणीयम्। यथैहि वेह ग्रहणात् विधि प्रार्थते एवं प्रतिषेधोऽपि प्राप्नोति। अर्थात वे ग्रहणात् यथा विधि प्रार्थते एवं प्रतिषेधो प्राप्नोति, तत्र अन्येन न स्यात् इत्थमत्र प्रतिपादितवान्। अत्र प्रदीप ग्रन्थः नास्ति, किन्तु उद्योतकारः कथयति वेयः इति सूत्रेण लिटि सम्प्रसारणं निषिध्यते इति भावः। वेयः इति सूत्रं वर्तते, तेन लिट् परे सम्प्रसारणस्य प्रतिषेधः जायते। अत्र प्रश्नः भवति, तर्हि वेयः इति यत् सूत्रं वर्तते तस्य कः अर्थः
येन अत्र प्रतिषेधः भवति सम्प्रसारणस्य। तद्विषये वयं विचारयामः। यतो हि अत्र सूत्रकारः वेय इति सूत्रे कहते वेयो न सम्प्रसारणं लिटि, वेय धातोः सम्प्रसारणं लिटि परे न भवति इति एतत् सूत्रस्य अर्थः। अतः अत्र वेयः इति सूत्रेण लिटि सम्प्रसारणं निषेध्यते। अग्रे तावत् आक्षेपः भवति न वा यकार प्रतिषेधः ज्ञापकः अप्रतिषेधः, अर्थात अयं यः दोषः भवतः अत्र दर्शितः सः दोषः अत्र न भवति। प्रश्नः भवति किं कारणं? तदो उच्यते यदयं लिटि वयो यः इति वयेर् यकारस्य सम्प्रसारणस्य प्रतिषेधं शास्ति तज्ज्ञाप्यति आचार्यः न वेयः वेयग्रहणात् वयेः सम्प्रसारण प्रतिषेधो भवति। अर्थात लिटि वयो यः इति सूत्रेण अत्र वयेः यकारस्य सम्प्रसारणस्य प्रतिषेधः अत्र अनेन सूत्रेण क्रियते। तेन आचार्यः ज्ञापयति यत् न वेयग्रहणात् वयेः सम्प्रसारण प्रतिषेधः भवति, वेयग्रहणात् वयेः सम्प्रसारण प्रतिषेधः न भवति इति न वक्तुं शक्यते इति यज्ञापनं क्रियते। कथं? नैतदस्ति ज्ञापकम्। कथं ज्ञापकमस्ति? पित्यभ्यासार्थमेतस्यात्, पिति अभ्यासार्थमेतस्यात्, पिति परे अर्थात पित् प्रत्यय परे अत्र अभ्यासार्थम एतस्यात् अयं प्रतिषेधः स्यात्। वयोः पित्सु वचनेषु अभ्यास यकार संप्रसारणं न भवेत्, अर्थात पित्सु वचनेषु अभ्यास यकार संप्रसारणं न भवेत्, गित्सु भवेत् नाम। पुनः प्रश्नः भवति ननु च वेयग्रहणादेव वयेः पित्स्वपि वचनेषु अभ्यास यकार संप्रसारण प्रतिषेधः सिद्धः, अर्थात वेयग्रहणादेव वयस्यापि ग्रहणं स्यात्, वयेः अपि ग्रहणं स्यात्, तत्र पित्सु अपि वचनेषु अभ्यास यकार संप्रसारण प्रतिषेधः सिद्ध एव। तद्वान् कथं पृथक् सूत्रं कृतवान्? उच्यते न सिद्ध्यति। किं कारणं न सिद्ध्यति? उच्यते किति तत्र अनुवर्तते, किति इत्यस्य अनुवर्तनं भवति। तो एवं वयमपि वयेः पित्सु वचनेषु अभ्यासस्य यकार संप्रसारण न प्राप्नोति। एवं वय इति वेयो वैः इत्यत्र वै इति यः आदेशः भवति तत्र पित्सु अर्थात पित् प्रत्ययेषु, पित् प्रत्ययः कः के भवन्ति? तत्र यथा तिप् सिप् मिप् एते प्रत्ययाः तत्र ये आदेशाः ते पित् कथ्यन्ते। तो एवं रूपेण अत्र कित् इत्यस्य अनुवर्तनात् वयेः पित्सु वचनेषु अभ्यासस्य यकारस्य सम्प्रसारणं न प्राप्नोति। किं कारणं? हलादिः शेषेण बाध्यते, हलादि शेषेण तस्य बाधः भवति। उच्यते नात्र हलादिः शेषः प्राप्नोति, अत्र हलादि शेषः न प्राप्नोति। प्रश्नः भवति किमर्थं न प्राप्नोति? तदा उच्यते अग्रे तत्र कथनं भविष्यति, अभ्यास संप्रसारणं हलादिशेषात् विप्रतिषेधे, अर्थात हलादिशेषात् विप्रतिषेधेन अत्र अभ्यास संप्रसारणं भवति, अनन्तरं तत्र हलादिशेषादिकार्यं जायते इति कथनस्य आशयः। स एष वयेः यकार संप्रसारण प्रतिषेधः पीति अभ्यासार्थः न तु ज्ञापकार्थः भवति एवं रूपेण भाष्यकारः प्रतिपादयति। अग्रे तावत् अत्रैव अपरं वार्तिकं वर्तते, पित्यभ्यासार्थमिति चेत् न अविशिष्टत्वात्, अर्थात पिति अभ्यासार्थम इति चेत्, पिति अभ्यासार्थम एतत् कार्यं वर्तते इति भवान् कथयति चेत् तन्न किं कारणम्? अविशिष्टत्वात्, तत् अविशिष्टं नास्ति, तत् अविशिष्टम् अस्ति, विशिष्टं नास्ति इत्यर्थः। अविशेषेण प्रतिषेधः निमित्तं तत्र किति, तत्र अविशेषेण प्रतिषेधः विशेषेण नास्ति, अविशेषण नाम सामान्येन प्रतिषेधः वर्तते। तेन निमित्तं तत्र किति, तत्र किति इति निवृत्तं, तेन अत्र न भविष्यति। आतश्च अविशेषेण वेयो पित्सु वचनेषु अभ्यास संप्रसारणं नेष्यते, अपि च अत्रैव अविशेषेण वेयः अपि यथा वयेः न भवति तथा वेयः अपि पित्सु वचनेषु अभ्यास संप्रसारणं न इष्यते,
तेन ववौ वविथ इत्येव रूपं सिद्ध्यति। अत्र अग्रे उच्यते विकृतिग्रहणं खल्व प्रतिषेधे क्रियते। अर्थात वेयः वै इति आदेशे तत्र विकृतिस्वरूपं वेयः वै भवति, तस्याः प्रतिषेधे विषये तत्र ग्रहणं कर्तुं शक्यते, न च विकृतिः प्रकृतिं गृह्णाति। अर्थात प्रकृतिः विकृतिं गृह्णाति किन्तु विकृतिः प्रकृतिं न गृह्णाति इति एवं रूपेण एतस्य विषये विचारः सञ्जातः। अत्र एतत् सूत्रस्य विचारः अत्र भाष्यदृष्ट्या अत्र सम्पन्नः। अत्र यः शब्दः वर्तते विकृतिग्रहणं खल्व प्रतिषेधे क्रियते इत्यस्य तात्पर्यं कैयटः कथयति, कश्चित् ब्रूयात् वेयः इति सूत्रं मा कार्य। कश्चित् वेयः सूत्रस्य कथनस्य आवश्यकता नास्ति। वै ग्रहणेन वेयाग्रहणम् इत्यादि सम्प्रसारण प्रतिषेधः भविष्यति इत्याशङ्क्य उक्तं विकृतिग्रहणं खल्वत् प्रतिषेधे क्रियते। यद्यपि वयः यकारस्य प्रतिषेधः कथितः न च वेयः यकारः अस्ति, तथापि पुष्कलपरिहारं वक्तुम् एतत् आश्रितम् एवं रूपेण एतस्य विषयेपि किञ्चित् चिन्तनं वर्तते। बहु तत्र नूतनं चिन्तनं नास्ति, केवलं व्याख्यानपरमेव स्वरूपम् एतस्य वर्तते। अतः अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।